हरे ओम सहस्रसे रेखा पुरुखः सहस्राक्षः सहस्रपात स भूमिज्ञो सर्पात स पृथवात्य तिष्ठद्दशाङ्गुलम् पुरुख एवेदग्गो सर्वं जतभूतं यच्च भाव्यम् उतामृततवस्येषानो जदन्येनातिरोहति एतावानस्य महिमा तो ज्यायांश्च पुरुखः पादोऽस्य विषवा भूतानि त्रिपादस्या मृतं दिवे त्रिपादोर्ध्व उदयित पुरुखः पादोऽस्येह भवत पुनः ततोऽभ्यखवाङ्भ्यकरा मत्सासना न सने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः सम्भृतं पृखदाज्यम् पशुंस्तांश्चक्रे वायव्यानारण्य ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतरेचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावो हजज्ञिरे तस्मात् अजा वयः तञ्जज्ञं परेः परोक्षं पुरुखं जातमग्रतः तेन देवा अयजन्त साधिया रेखायश्च जे यत्पुरुखं व्यदधोः कतिधाभ्यकल्पयन् मुखं किमस्यासेत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ऊरू तदस्य जतवैश्यः पद्भ्याग्मुषूदरो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा दग्निरजायत नाभ्या आसीदन्तरिक्षगु शीर्षणोद्योः समवर्तत पद्भ्याम्भो मृद्धेशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रेखम इदमः शरद्धविः सप्तास्यासन् परिधयस्त्रेः सप्तसमिधः कृताः देवा यद्यज्ञन्तन्वान् अबध्नन् पुरुखं पशुम् जज्ञे न जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त जतरा पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा वेदधद्रूपमेते तन्मर्त्यस्य देवत्वमाजा न मगरे वेदाहमेतं पुरुखं महान्तम द्वितीयवर्णं तमसः परस्तात् तमेव वेदित्वा ते मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ते धीरास्तस्मिन् हतस्थुर्भुवनान्निविश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मजे रुचं ब्राह्मं जनयन्तो देवा
अग्रे तदब्रुवन्न जस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा आसन्नुवासे श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातम् ईषणान्येखाणमोम एखाण सर्वलोकम् ईखाण हरे ओम।